ओङ्कारं लक्ष्मीरूपं तु विष्णुं हृदयमव्ययं विष्णुमानन्दमव्यक्तं ह्रीङ्कारं बीजरूपिणीं क्लीं अमृतानन्दिनीं भद्रां सत्यानन्ददायिनीं श्रीदैत्यशमनीं शक्तिं मालिनीं शत्रुमर्दिनीं तेजप्रकाशिनीं देवी वरदां शुभकारिणीं ब्राह्मी च वैष्णवीं रौद्रीं कालिकारूपशोभिनीं अकारे लक्ष्मीरूपं तु उकारे विष्णुमव्ययं मकारः पुरुषो व्यक्तो देवी प्रणव उच्यते। सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभं तन्मध्ये निकरं सूक्ष्मं ब्रह्मरूपं व्यवस्थितम्। ओङ्कारं परमानन्दं सदैव सुखसुन्दरीं सिद्धलक्ष्मी मोक्षलक्ष्मी आद्यलक्ष्मी नमोऽस्तु ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते। प्रथमं त्र्यम्बका गौरी, द्वितीयं वैष्णवी तथा तृतीयं कमला प्रोक्ता, चतुर्थं सुन्दरी तथा पञ्चमं विष्णुशक्तिश्च षष्ठं कात्यायनी तथा वाराही सप्तमं चैव अष्टम्यं हरिवल्लभा, नवमी खड्गिनी प्रोक्ता, दशमं चैव देविका, एकादशं सिद्धलक्ष्मीर्द्वादशं हंसवाहिनी। एतत् स्तोत्रवरं देव्या ये पठन्ति सदा नराः सर्वोपद्भ्यो विमुच्यन्ते नात्र कार्या विचारणा। एकमासं द्विमासं च त्रिमासं मासचतुष्टयं पञ्चमासं च षण्मासं त्रिकालं यः सदा पठेत्। ब्राह्मणः क्लेशितो दुःखी दारिद्र्यामयपीडितः जन्मान्तरसहस्रोत्थैर्मुच्यते सर्वकिल्बिषैः। दरिद्रो लभते लक्ष्मीम् अपुत्रः पुत्रवान् भवेत्। धन्यो यशस्वी शत्रुघ्नो वह्निचौरभयेषु च। शाकिनी भूतवेताल सर्पव्याघ्रनिपातते। राजद्वारे सभास्थाने कारागृहनिबन्धने। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्राह्मणा नित्यं दारिद्र्यं न च बाधते। सर्वपापहरा लक्ष्मीः सर्वसिद्धिप्रदायिनी। ओङ्कारं लक्ष्मीरूपं तु विष्णुं हृदयमव्ययं विष्णुमानन्दमव्यक्तं ह्रीङ्कारं बीजरूपिणीं क्लीं अमृतानन्दिनीं भद्रां सत्यानन्ददायिनीं श्रीदैत्यशमनीं शक्तिं मालिनीं शत्रुमर्दिनीं तेजप्रकाशिनीं देवी वरदां शुभकारिणीं ब्राह्मी च वैष्णवीं रौद्रीं कालिकारूपशोभिनीं अकारे लक्ष्मीरूपं तु उकारे विष्णुमव्ययं मकारः पुरुषो व्यक्तो देवी प्रणव उच्यते। सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभं तन्मध्ये निकरं सूक्ष्मं ब्रह्मरूपं व्यवस्थितम्। ओङ्कारं परमानन्दं सदैव सुखसुन्दरीं सिद्धलक्ष्मी मोक्षलक्ष्मी आद्यलक्ष्मी नमोऽस्तु ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते। प्रथमं त्र्यम्बका गौरी, द्वितीयं वैष्णवी तथा तृतीयं कमला प्रोक्ता, चतुर्थं सुन्दरी तथा पञ्चमं विष्णुशक्तिश्च षष्ठं कात्यायनी तथा वाराही सप्तमं चैव अष्टम्यं हरिवल्लभा, नवमी खड्गिनी प्रोक्ता, दशमं चैव देविका, एकादशं सिद्धलक्ष्मीर्द्वादशं हंसवाहिनी। एतत् स्तोत्रवरं देव्या ये पठन्ति सदा नराः। सर्वोपद्भ्यो विमुच्यन्ते नात्र कार्या विचारणा। एकमासं द्विमासं च त्रिमासं मासचतुष्टयं पञ्चमासं च षण्मासं त्रिकालं यः सदा पठेत्। ब्राह्मणः क्लेशितो दुःखी दारिद्र्यामयपीडितः जन्मान्तरसहस्रोत्थैर्मुच्यते सर्वकिल्बिषैः। दरिद्रो लभते लक्ष्मीम् अपुत्रः पुत्रवान् भवेत्। धन्यो यशस्वी शत्रुघ्नो वह्निचौरभयेषु च। शाकिनी भूतवेताल सर्पव्याघ्रनिपातते। राजद्वारे सभास्थाने कारागृहनिबन्धने। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं। स्तुवन्तु ब्राह्मणा नित्यं दारिद्र्यं न च बाधते। सर्वपापहरा लक्ष्मीः सर्वसिद्धिप्रदायिनी। ओंकारं लक्ष्मीरूपं तु विष्णुं हृदयमव्ययं विष्णुमानन्दमव्यक्तं ह्रीङ्कारं बीजरूपिणीं क्लीं अमृतानन्दिनीं भद्रां सत्यानन्ददायिनीं श्रीदैत्यशमनीं शक्तिं मालिनीं शत्रुमर्दिनीं तेजप्रकाशिनीं देवी वरदां शुभकारिणीं ब्राह्मी च वैष्णवीं रौद्रीं कालिकारूपशोभिनीं। अकारे लक्ष्मीरूपं तु उकारे विष्णुमव्ययं मकारः पुरुषो व्यक्तो देवी प्रणव उच्यते। सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभं तन्मध्ये निकरं सूक्ष्मं ब्रह्मरूपं व्यवस्थितम्। ओंकारं परमानन्दं सदैव सुखसुन्दरीं सिद्धलक्ष्मी मोक्षलक्ष्मी आद्यलक्ष्मी नमोऽस्तु ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते। प्रथमं त्र्यम्बका गौरी, द्वितीयं वैष्णवी तथा तृतीयं कमला प्रोक्ता, चतुर्थं सुन्दरी तथा पञ्चमं विष्णुशक्तिश्च षष्ठं कात्यायनी तथा वाराही सप्तमं चैव अष्टम्यं हरिवल्लभा। नवमी खड्गिनी प्रोक्ता दशमं चैव देविका। एकादशं सिद्धलक्ष्मीर्द्वादशं हंसवाहिनी। एतत् स्तोत्रवरं देव्या ये पठन्ति सदा नराः सर्वोपद्भ्यो विमुच्यन्ते नात्र कार्या विचारणा। एकमासं द्विमासं च त्रिमासं मासचतुष्टयं पञ्चमासं च षण्मासं त्रिकालं यः सदा पठेत्। ब्राह्मणः क्लेशितो दुःखी दारिद्र्यामयपीडितः जन्मान्तरसहस्रोत्थैर्मुच्यते सर्वकिल्बिषैः। दरिद्रो लभते लक्ष्मीम् अपुत्रः पुत्रवान् भवेत्। धन्यो यशस्वी शत्रुघ्नो वह्निचौरभयेषु च। शाकिनी भूतवेताल सर्पव्याघ्रनिपातते। राजद्वारे सभास्थाने कारागृहनिबन्धने। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं। स्तुवन्तु ब्राह्मणा नित्यं दारिद्र्यं न च बाधते। सर्वपापहरा लक्ष्मीः सर्वसिद्धिप्रदायिनी। ओंकारं लक्ष्मीरूपं तु विष्णुं हृदयमव्ययं विष्णुमानन्दमव्यक्तं ह्रीङ्कारं बीजरूपिणीं क्लीं अमृतानन्दिनीं भद्रां सत्यानन्ददायिनीं श्रीदैत्यशमनीं शक्तिं मालिनीं शत्रुमर्दिनीं तेजप्रकाशिनीं देवी वरदां शुभकारिणीं ब्राह्मी च वैष्णवीं रौद्रीं कालिकारूपशोभिनीं। अकारे लक्ष्मीरूपं तु उकारे विष्णुमव्ययं मकारः पुरुषो व्यक्तो देवी प्रणव उच्यते। सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभं। तन्मध्ये निकरं सूक्ष्मं ब्रह्मरूपं व्यवस्थितम्। ओङ्कारं परमानन्दं सदैव सुखसुन्दरीं सिद्धलक्ष्मी मोक्षलक्ष्मी आद्यलक्ष्मी नमोऽस्तु ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते। प्रथमं त्र्यम्बका गौरी, द्वितीयं वैष्णवी तथा तृतीयं कमला प्रोक्ता, चतुर्थं सुन्दरी तथा पञ्चमं विष्णुशक्तिश्च षष्ठं कात्यायनी तथा वाराही सप्तमं चैव अष्टम्यं हरिवल्लभा, नवमी खड्गिनी प्रोक्ता, दशमं चैव देविका, एकादशं सिद्धलक्ष्मीर्द्वादशं हंसवाहिनी। एतत् स्तोत्रवरं देव्या ये पठन्ति सदा नराः सर्वोपद्भ्यो विमुच्यन्ते नात्र कार्या विचारणा। एकमासं द्विमासं च त्रिमासं मासचतुष्टयं पञ्चमासं च षण्मासं त्रिकालं यः सदा पठेत्। ब्राह्मणः क्लेशितो दुःखी दारिद्र्यामयपीडितः जन्मान्तरसहस्रोत्थैर्मुच्यते सर्वकिल्बिषैः। दरिद्रो लभते लक्ष्मीम् अपुत्रः पुत्रवान् भवेत्। धन्यो यशस्वी शत्रुघ्नो वह्निचौरभयेषु च शाकिनी भूतवेताल सर्पव्याघ्रनिपातते। राजद्वारे सभास्थाने कारागृहनिबन्धने ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकं स्तुवन्तु ब्राह्मणा नित्यं दारिद्र्यं न च बाधते। सर्वपापहरा लक्ष्मीः सर्वसिद्धिप्रदायिनी।